श्रीनारायणकवच। राजोवाच। यया गुप्तः सहस्राक्षः सहावान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुबुधे श्रियं। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वरमाह तदहैकमनाः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य स पवित्र उदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नह्येद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये ढकारं शिखया दिशेत् वेकारं योत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमत्स्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फलं तं तत्सर्वदिक्षु विनिर्देशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचर्माश्रिगदेषु चाप पाषाणधारोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपदंशगर्भाः रक्षत्वसोमाध्वनियज्ञकल्पः स्वदंष्ट्रियोन्नीतधरो वराहः रामोद्रिकूटे स्वधविप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहेन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्दयाशङ्गवमात्यवेणुः नारायणः प्राण्ढौदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेशौतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्धग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथा वातशको हुताशः गदेश निष्पर्शन विस्फुलिङ्गे निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे
पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम क्षिन्धि छिन्धि चक्षूंसि चरमञ्छदचन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो निर्भय एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो एव वा शर्वाणेतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुणो भगवान् स्तोत्रस्थो भक्षन्दो मयप्रभुः रक्षत्वशेषकृक्षेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधिलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः शमन्ताद्दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोभभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेशस्यञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्मृतेत् सद्यः साधुसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौषामनुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुयक्षयः गगनान्यपतत् सद्यः शविमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच या इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् श्रीकृष्णार्पणमस्तु।
श्रीनारायणकवच। राजोवाच। यया गुप्तः सहस्राक्षः सहावान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुबुधे श्रियम्। भगवंस्तन्ममाख्याहि पद्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वरमाह तदहैकमनाः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य स पवित्र उदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नह्येद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये ढकारं शिखया दिशेत् वेकारं योत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमत्स्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फलं तं तत्सर्वदिक्षु विनिर्देशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचर्माश्रिगदेषु चाप पाषाणधारोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतंसगर्भाः रक्षत्वसोमाध्वनियज्ञकल्पः स्वदंष्ट्रियोन्नीतधरो वराहः रामोद्रिकूटे स्वधविप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आशङ्गवमात्यवेणुः नारायणः प्राण्ढौदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेशौतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्धग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथा वातशको हुताशः गदेशनिष्पर्शन विस्फुलिङ्गे निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्रे
पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम क्षिन्धि छिन्धि चक्षूंसि चरमञ्छदचन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो निर्भय एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो एव वा शर्वाणेतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुणो भगवान् स्तोत्रस्थो भक्षन्दो मयप्रभुः रक्षत्वशेषकृक्षेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधिलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः शमन्तादन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोभभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्मृतेत् सद्यः साधुसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौषामनुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुयक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच या इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् श्रीकृष्णार्पणमस्तु।
श्रीनारायणकवच राजोवाच यया गुप्तः सहस्राक्षः सहावान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुबुधे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वरमाह तदहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नह्येद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये ढकारं शिखया दिशेत् वेकारं योत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमत्स्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फलं तं तत्सर्वदिक्षु विनिर्देशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्महापतगेन्द्रपृष्ठे दरारिचर्माश्रिगदेषु चाप पाषाणधारोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्नपतंशगर्भाः रक्षत्वसोमाध्वनियज्ञकल्पः स्वदंष्ट्रियोन्नीतधरो वराहः रामोऽद्रिकूटे स्वधविप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पातु पथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहेन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आशङ्गवमात्यवेणुः नारायणः प्राण्ढौदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेशौतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्धग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथा वातशको हुताशः गदेशनिष्पर्शन विस्फुलिङ्गे निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धान प्रमथप्रेतमात्रे
पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम क्षिन्धि छिन्धि चक्षूंसि चरमञ्छदचन्द्रछादय दुषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत्केतुभ्यो निर्भय एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो एव वा शर्वाण्येतानि भगवन्नामरूपास्त्रिकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुणो भगवान् स्तोत्रस्थो भक्षन्दो मयप्रभुः रक्षत्वशेषकृक्षेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधिलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः शमन्ताद्दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोभभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्यञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्मृतेत् सद्यः साधुसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन्दुजः योगधारणया स्वाङ्गं जहौषामनुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुयक्षयः गगनान्यपतत्सद्यः शविमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच या इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् श्रीकृष्णार्पणमस्तु।